वेदस्रष्टा वेदद्रष्टा वेदनादो वेदविधि वेदगात्रो वेदमन्त्रो वेदधामो वेदक्रमः दीनबन्धुर्लोकनाथो देवदेवो जगत्पतिः मृत्युहर्ता प्राणदाता जीवमित्रोदयानिधिः जीवकर्ता जीवभर्ता जीवनेता जीवगतिः जीवत्राता जीवभ्राता जीवशास्ता जीवपतिः मत्स्यरूपो महातेजः सोमकासुरभञ्जनः वेदोद्धर्ता वेदधाता वेदमन्त्रार्थबोधकः कूर्मरूपो महाकायो मन्दराचलचालकः श्रीवैष्णवी वेषधारी सुधारसप्रदायकः क्रोढरूपो महाकारो भूदेवी देहधारकः हिरण्यासुरसंहर्ता सत्यधर्मसंस्थापकः त्रिपादव्याप्तलोकेशः इन्द्रादिदेवतार्चितः बलिदानवसंहारी त्रिगुणातीतविग्रहः सिंहो हंसो नारसिंहः स्तम्भोद्भवस्वयंभुवः परात्परः परन्धामः सुन्दर इन्दिरेश्वरः दानवान्तको देवेशः प्रह्लादभक्तपालकः जगन्नुतमृगाकारः ज्वलितानलवीक्षणः हरीश्वरो नराकारः दंष्ट्रानलभयङ्करः अरुणकान्तिसंयुक्तः करुणावरुणालयः ब्रह्मादिदेवताराध्य नारदार्चितविग्रहः रमासंस्थितवामाङ्कः चराचरविराजितः विश्वरूपो विशालाक्षः फालनेत्रानलोज्ज्वलः निग्रहानुग्रहासक्तः उग्रभासुरविग्रहः सदा शान्तसमायुक्तः भक्तलोकसमन्वितः साकारो वीरगम्भीर सुरासुरनरेश्वरः विश्ववन्दितो विश्वेशो विरक्तो भक्तपूजितः सर्वजगज्जनानन्दो ज्ञानभक्तभयापहः विप्रपूज्यो विप्रसेव्यो विप्रवर्यो विप्रेश्वरः विप्रहितो विप्रानन्दो विप्रेन्द्रो विप्रवन्दितः वॉइस एंड